तदेव विवरणं करोति यद विप्रस मह्यम विप्रेण मह्यम देहि, अर्थात देव विप्रेण याचितं विप्रेण मह्यम देहीति प्रवर्तितं प्रतिजानीते। इदम् अनया रीत्या अत्र ज्ञातव्यं यद एकः याचितः एकेन गौः याचिता, याचिते सति यदा इदं जानाति यद अयं जनः मां गां दास्यति, तदा अस्य वाक्यस्य प्रयोगः। एक व्यक्ति ने गो की याचना किया, याचना करने के बाद जब उसको यह ज्ञात हो गया कि मेरे द्वारा याचित वस्तु प्राप्त हो जाएगी, उस समय यह वाक्य प्रयोग होता है, विप्रायगाम प्रतिशृणोति आशृणोति वा। तो तदेव विवरणं करोति विप्रेण मह्यम देहीति प्रवर्तितं प्रतिजानीते। अग्रिमं सूत्रं वर्तते अनुप्रतिगृणश्च। प्रति अनुधातु अनु अथवा प्रति अर्थात अनु उपसर्गक ग्री धातु, प्रति उपसर्गक ग्री धातो हो यद कारकम यद कर्तृकारकम तस्य कर्तृकारकस्य संप्रदान संज्ञा भवति। अत्र भवति किम यद ग्री धातु निगरणे अर्थे विद्यते, ग्री निगरणे गिरति। तो ग्री निगरणे यद्यपि धातु पाठे ग्री धातु निगरणे रूपे अर्थे विद्यते, किंतु अत्र अनु इत्युपसर्ग बलात् प्रतीति उपसर्ग बलात् उच्चारणे अर्थे भवति। अत्र ग्री धातु प्रति उपसर्ग ग्री धातु ग्री धातोः उच्चारणम् अर्थः एवमेव अनु उपसर्ग ग्री धातोः उच्चारणम् अर्थः। तत्र भवति किम अयं विषयः यज्ञस्य यज्ञे कर्मणि किं भवति यद एकः मंत्रम् उच्चारयति अन्येन तं प्रेरयति। अध्वर्युः मंत्रम् उच्चारयति, अन्यः तं प्रेरयति। तो यह प्रेरयति यह प्रेरयति, तो प्रेरणायाः यह कर्ता तस्यैव संप्रदान संज्ञा भवति। तदेव लिखितम् आभ्यां गृणातेः कारकं पूर्व व्यापारस्य कर्तृभूतम् उक्त संज्ञं स्यात्। होत्रे अनुगृणाति प्रतिगृणाति। तदेव लिखितं होता प्रथमं संसति। संसति इत्यस्य अर्थः उच्चारयति। होता प्रथमं मंत्रम् उच्चारयति। तो उच्चारयति इत्यस्य कर्ता विद्यते होत्री इति पदम्। संसति धात्वर्थ क्रिया निरूपितं कर्तृत्वं विद्यते होतरि इत्यत्र। तम अध्वर्युः प्रोत्साहयति, अर्थात अध्वर्युः प्रोत्साहनं करोति यद त्वं मंत्रम् उच्चारय। तत्र संसति क्रियायाः यह कर्ता होता इति तस्य कर्तुरेव संप्रदान संज्ञा। अतः सच कर्ता अस्ति होता इति, अतः होतृपदस्यैव संप्रदान संज्ञा जातायां चतुर्थी होत्रे प्रतिगृह्णाति होत्रे अनुगृह्णाति इति। होता प्रथमं संसति तम अध्वर्युः प्रोत्साहयति। परिक्रयणे संप्रदानम् अन्यतरस्याम्। परिक्रयणे क्रयणं किं भवति? क्रयणं परिक्रयणं। क्रयण क्या है कि मूल्य दे करके हमेशा के लिए
वस्तु को अपने पास रख लेना, वस्तु को खरीद लेना ही क्रयण है। अर्थात मूल्यम दत्वा तत्समानं मूल्यम दत्वा यद वस्तु सर्वदा सर्वकालस्य कृते अस्माकं भवति तदस्ति क्रयः। किंतु निश्चित समयस्य कृते यद वस्तु अस्माकं पार्श्वे भवति तदस्ति परिक्रयणम्। निश्चित कालस्य कृते सर्वदा सर्वस्य कालस्य कृते यदि वस्तु अस्माकं पार्श्वे भवति तदा तु क्रयः भवति। किंतु यदि निश्चित कालस्य कृते निश्चितस्य समयस्य कृते यद वस्तु अस्माकं पार्श्वे भवति वेतनादिकं दत्वा तद भवति परिक्रयणं। तस्मिन् परिक्रयणे, तो परिक्रयणे संप्रदानम् अन्यतरस्याम्, परिक्रयणे अर्थे संप्रदान संज्ञा भवति विकल्पेन। तत्र किन्नाम अस्ति परिक्रयणम् इति परिक्रयणस्यैव व्याख्यां कर्तुमाह नियतकालं वृत्त्या स्वीकरणम्। वृत्त्यः अनुचरः अनुचरं स्वीकरोति नियतकालस्य कृते निश्चितस्य कालस्य कृते। यदि अनिश्चित कालस्य कृते अर्थात सर्वस्य कालस्य कृते सर्वसमय कृते यदि अस्माकं पार्श्वे नियत मूल्यं दत्वा यदि कश्चित् वस्तु भवति तद तु क्रयः भविष्यति। किंतु वेतनादिकं दत्वा नियत काल कृते यदा किमपि अहं स्वीकरोमि, यः कश्चन जनः स्वीकरोति तदा तु परिक्रयणं भवति। और तस्मिन् साधकतमं परिक्रयणे साधकतमं यत् कारकं भवति तस्यैव कारकस्य संप्रदान संज्ञा। यथा विकल्पेन यथा देवदत्तः सताय परिक्रीतः, तो परिक्रीतः इत्यनेन परिक्रयणस्य प्रतीतिः तस्य परिक्रयणस्य साधकतमं किम् उपकृष्ट उत्कृष्ट कारकं किमस्ति, उत्कृष्ट कारणं किमस्ति, प्रकर्ष कारणम् उपकारक प्रकृष्टोपकारकत्वं कुत्र विद्यते, तो प्रकृष्टोपकारकत्वं विद्यते सत् इत्यत्र। यतोहि परिक्रयणस्य साधनं परिक्रयणस्य उपकृष्ट कारणं सत् रूप्यकाणि एव विद्यन्ते। अतः परिक्रयणस्य परिक्रयणस्य उपकृष्टता यत्र विद्यते तस्यैव संप्रदान संज्ञा। तो परिक्रयणस्य उपकृष्टता सत् इत्यत्र विद्यते। अतः सत्पदस्य संप्रदान संज्ञायां सताय परिक्रीतः इति प्रयोगः भवति। अत्र ही अब यहाँ एक चीज ये जानना चाहिए, आप लोक में अनुभव करिए कि आप कोई वस्तु खरीदना चाहते हैं, लेकिन खरीदेंगे कब, जब उसको खरीदने के लिए पैसा होगा। कोई व्यक्ति कोई वस्तु क्रय करना चाहता है, लेकिन क्रय कब कर पाएगा, परिक्रयण कब कर पाएगा, जब उसके पास उसको परिक्रयण करने के लिए पैसा हो, द्रव्य हो। अगर द्रव्य नहीं है तो परिक्रयण की इच्छा होने पर भी परिक्रयण नहीं कर सकता है। कोई व्यक्ति सेवक रखना चाहता है, ठीक है, ये सुनिश्चित है कि सेवक एक निश्चित समय के लिए ही हो सकता है, सर्वकाल के लिए नहीं हो सकता, तीनों काल के लिए नहीं हो सकता। तो कोई व्यक्ति अनुचर रखना चाहता है, सेवक रखना चाहता है, तो उसको देने के लिए यदि द्रव्य नहीं है, धन नहीं है, तो नहीं रखा जा सकता। अतः क्रयणं स्यात् परिक्रयणं वा स्यात्। क्रयणस्य उपकारकत्वं प्रकृष्टोपकारकत्वं क्रयणस्य द्रव्ये एव धने एव विद्यते। एवमेव क्रयणस्यापि
उपकारकत्वं धने एव विद्यते। तो यद प्रकृष्ट कारकम भवति तस्यैव संप्रदान संज्ञा सत इति प्रकृष्ट कारकम अत्र विद्यते। अतः सत इत्यस्य संप्रदान संज्ञायां सत्यां सताय परिक्रीतः इत्यादि प्रयोगाः भवन्ति। यदा संप्रदान संज्ञा न भवति तदा करण संज्ञा यतो हि प्रकृष्टोपकारकत्वं तत्र विद्यते। अतः साधकतमं करणम् इत्यनेन करण संज्ञायां संजातायां कर्तृकरणयोस्तृतीया इत्यनेन तृतीया विभक्ति भवति सतेन परिक्रीतः इति। इदानीम् आगतम् एकं वार्तिकं तादर्थे चतुर्थी। तो तादर्थे इत्यस्य कः अर्थः? तस्य अर्थः यस्सः अर्थः यस्य सः अर्थः प्रयोजनं यस्य सः तदर्थः तदर्थस्य भावः तादर्थ्यम् इति एकं विग्रहः इति एकः विग्रहः। द्वितीयस्य विग्रहः एवं भवति यद् तस्मै इदं तदर्थं तदर्थस्य भावः तादर्थ्यम्। तो तस्मै इदं तदर्थम् इति यदा अयं समासः तस्मै इदम् इति तदर्थं, तो तदर्थ शब्दात् गुणवचन ब्राह्मणादिभ्यो सेई इत्यनेन सूत्रेण सेई प्रत्ययः भवति। सेई प्रत्ययस्य अर्थः अस्ति अत्र सम्बन्धः। यतो हि कृत तद्धित समासेभ्यः सम्बन्धाविधानं भाव प्रत्ययेन। अत्र तस्मै इति पदस्य इदम् इति पदेन सह तस्मै इति सुबन्तस्य इदम् इति सुबन्तेन सह समासः जातः। समासात् अयं स्यै प्रत्ययः। अतः स्यै प्रत्यय कृत तद्धित समासेभ्यः सम्बन्धाभिधानं भाव प्रत्ययः सम्बन्धाभिधानं भवति भाव प्रत्ययेन इति नियमेन अत्र सम्बन्धः अर्थः। सच सम्बन्धः कः इति जिज्ञासायां उपकारकत्वरूपः एव सम्बन्धः। अतः यद् उपकारकं भवति यच्च उपकार्यं भवति तत्र उपकारके एव चतुर्थी विभक्ति भवति न तु उपकार्ये। यथा मुक्तये हरिं भजति मुक्तये हरिं भजति। अत्र भजन क्रिया, तो भजन क्रियायाम् उपकारकत्वं विद्यते। भजन क्रियायाम् उपकारकत्वम् अथ च मुक्तिः अस्ति मुक्तौ अस्ति उपकार्यत्वम्। अत्र इदं वक्तुं शक्यते यद् प्रकृति विकृति भावः। तो मुक्तये हरिं भजति इत्यत्र भजन क्रिया मुक्तेः एव विद्यते, मुक्ति निमित्तका एव विद्यते। अतः मुक्तिपदात् अत्र चतुर्थी विभक्तिः मुक्तये हरिं भजति। एवमेव यूपाय दारु इत्यत्र यूपः किमर्थमस्ति, दारुः किमर्थमस्ति, तो दारु अस्ति यूपस्य कृते। अतः दारौ उपकारकत्वम् उपकार्यत्वं च यूपे। अतः यद् उपकार्ये प्रकृति विकृति भावे सति यः विकृतिः अस्ति विकृतित्वेन यद् विवक्षितमस्ति तस्मिन् विकृतौ एव चतुर्थी विभक्तिः जाता। चतुर्थी विभक्तिः भवति तादर्थे चतुर्थी वाच्या इत्यनेन वार्तिकेन। अतः यूपाय दारु मुक्तये हरिं भजतीति। दारुपदेन मदिरा न ग्राह्या, दारुपदेन तु काष्ठं ग्राह्यम्। कृपि संपद्यमाने च संपद्यमानः अर्थः कः, तो संपत्तिः संपद्यमानः। तकृप धातौ सति संपद्यमाने अर्थे चतुर्थी विभक्तिः भवति। भक्तिः
ज्ञानाय कल्पते। तो भक्ति ज्ञानाय कल्पते इत्यत्र अर्थात संपद्यते, संपद्यते इत्यस्य अर्थः कृतः जायते। तो भक्ति एव ज्ञान रूपेण परिवर्तितो भवति, भक्त्या एव ज्ञानम जायते। अतः अत्र कृपि संपद्यमानः संपत्तिः उत्पत्तिः इत्यादि अर्थः। परिवर्तनम कल्पते परिवर्तनम, जायते जनि प्रादुर्भावे प्रादुर्भावः भवति इत्यादि अर्थाः भवन्ति। तो यस्य यदरूपेण परिवर्तनं जायते, यस्य यदरूपेण परिवर्तनं भवति तत्रैव चतुर्थी विभक्तिः। यथा ज्ञानाय कल्पते कः भक्तिः, भक्तिः ज्ञानरूपेणैव परिवर्तितो भवति। अतः यः यस्मिन् रूपे परिवर्तिते भवति, यस्मिन् रूपे परिवर्तितो भवति तत्रैव चतुर्थी, तत्रैव चतुर्थी। अतः भक्तिः ज्ञानाय कल्पते। एवमेव उत्पातेन ज्ञापिते च। उत्पातः किं भवति? शुभाशुभ सूचकः भूत विकारः उत्पातः। शुभाशुभ सूचकः भूत विकारः उत्पातः। अत्र केचन कथयन्ति यद उत्पातः शुभ सूचकः न भवति, सर्वदा अशुभ सूचकः एव भवति। अतः अशुभ सूचकः यः भूत विकारः सः एव उत्पातः। तस्य उत्पातस्य ज्ञानम् येन कारणेन भवति, तद उत्पातस्य ज्ञापनम् येन भवति, तत्रैव चतुर्थी विभक्तिः। यथा वाताय कपिला विद्युत्, विद्युत् इत्यस्य नाना भेदाः, किन्तु तेषु भेदेषु एकः भेदः विद्यते कपिलात्मकः। तत्र वाताय इति अशुभ सूचकः। तो वात इति, वात अर्थात झंझावातः, वायोः आधिक्यं। यथा किंचित कालाद पूर्वमेव उड़ीसा क्षेत्रे अथ च वंग क्षेत्रे एकः वायोः उत्पातः आगतः। तो उत्पातः किमस्ति? अशुभ सूचकः। उत्पातकत्वं नाम अशुभ सूचकत्वं। तस्य अशुभ सूचकस्य ज्ञापकः यः भवति तत्रैव चतुर्थी विभक्तिः। तो अशुभ सूचकस्य ज्ञापकं किं? वात इति। अतः वात शब्दात् चतुर्थी विभक्ति। वाताय कपिला विद्युत्। एवमेव हित योगेपि, हित पदार्थस्य हित सुख इति। तो हित योगेपि हित शब्दस्य हित शब्देन सह यस्य प्रातिपदिकार्थस्य संबंधः तत्रापि चतुर्थी विभक्तिः भवति। ब्राह्मणाय हितं। चतुर्थी तदर्थार्थ वल हित सुख रक्षितैः इत्यनेन सूत्रेण चतुर्थी समासः भवति। यदि हित योगे चतुर्थी न स्यात् तदा चतुर्थीम् उद्दिश्य हित शब्देन सह समास विधानस्य वैयर्थ्यापत्तिः स्यात्। तद वैयर्थापत्ति धिया कल्प्यते यद हित शब्द योगेपि हित पदार्थेन सह संबंधेपि चतुर्थी विभक्ति ही जायते। हितं सुखकृतम् इति। नमो नमः। धन्यवादाः।